सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन साधकः सः परोपकारशीलः, तस्य अनुष्ठानक्रमं व्यवहारं च जनाः बहुधा प्रशंसन्ति स्म। कदाचित् कश्चन भक्तः तदीयम् आश्रमम् आगतवान्। आश्रमे कश्चन जलपूर्णः कलशः अग्नियुक्ता अङ्गारधानी च तस्य साधकस्य पार्श्वे आसीत्। तदुभयं सर्वदा तस्य साधकस्य पार्श्वे भवति स्म। एतत् किमर्थम् इति तेन भक्तेन न ज्ञातम्। अतः सः साश्चर्येण अपृच्छत्, श्रीमन्, जलपूर्णः कलशः अग्निपूर्णा अङ्गारधानी च सर्वदा भवतः पार्श्वे किमर्थं भवति इति। तदा सः साधकः अवदत्, वत्स, अहं मम कामनाः जले मज्जयितुम् इच्छामि, अहङ्कारं च दग्धुमिच्छामि। जलकलशस्य अग्नेः च दर्शनात् आत्मना करणीयस्य कार्यस्य स्मरणं भवति। दुर्गुणाः निवारणीयाः इत्येतत् कदापि विस्मृतं न भवेत्। अतः एतदुभयं स्वसमीपे स्थापयामि इति। महात्मन्, किमेतत् उच्यते भवता? भवान् तु साधनमार्गे उच्चस्थाने वर्तते। एतादृशं भवन्तं दुर्गुणाः कथं स्प्रष्टुम् अर्हेयुः इति अपृच्छत् भक्तः। भोः, भ्रान्तिः भवतः। उन्नते स्थाने स्थितस्य पतनं भवितुम् अर्हति क्षणमात्रेण एव। मम पतनं भवितुं न अर्हति इति केनापि न चिन्तनीयम्। सामान्यस्य पतनं भवितुम् अर्हति सामान्यम्। उन्नते स्थाने स्थितस्य पतनस्य परिणामः भवितुम् अर्हति घोरः। अतः उन्नते स्थाने स्थितवता अपि दुर्गुणेभ्यः आत्मनः रक्षणे अवधानं देयम् एव। श्रीमन्, भवतः साधना तथा प्रबला अस्ति येन भवती दुर्गुणाः न उत्पद्येरन् एव। सर्वगुणसम्पन्नः अस्ति भवान्, पुनरपि अवदत् भक्तः। सर्वगुणसम्पन्नः भवति भगवान् एकः एव। यस्मिन् दिने अहं सर्वगुणसम्पन्नः अस्मि इति भावः मयि उत्पद्येत, तस्मिन् एव दिने मम अधःपतनम् अपि निश्चितम्। अस्तु नाम, कामनाहङ्कारयोः विषये एव किमर्थम् अधिकम् अवधानं भवतः? यदि अल्पा अनवधानता स्यात् तर्हि कापि कामना उत्पद्येत एव। अनवधानतायां सत्याम् अहङ्कारः जन्म प्राप्य महतीं वृद्धिं प्राप्नुयात्। दुर्गुणेषु अनयोः निग्रहः निवारणं च भवति महते क्लेशाय। अतः एव अनयोः विषये एव अधिकावधानवान् भवामि अहम् इति अवदत् साधकः।